ओम शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। दैवी गायत्री छन्दः प्राणायामि विनियोगः। ओम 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 ममोपात्त समस्त दुर्दक्षे द्वारा श्री परमेश्वर प्रीत्यर्थं शिवगोत्रोर्भवस्य रामस्वामी नामधेयस्य सुब्रह्मण्य नामधेयस्य वेंकटेश्वरी नाम्याः नंदगोपालगोत्रोर्भवस्य राजेश नामधेयस्य प्रीति नाम्याः निवेश नामधेयस्य तेजश्री नाम्याः शिवगोत्रोर्भवस्य शंकररामन नामधेयस्य दीक्षा नामधेयस्य धियान स्वस्तिक नामधेयस्य सह कुटुंबानां पैटपालगोत्रोर्भवस्य गुड्डुमुल्ल वेंकटेश नामधेयस्य कल्याणी नाम्याः यशश्री लक्ष्मी नामधेयस्य वेंकटराव नामधेयस्य रामलक्ष्मी नाम्याः सह कुटुंबानां भारद्वाज गोत्रोर्भवस्य कल्किन श्वेत नामधेयस्य श्याम नामधेयस्य श्वेता नाम्याः सागर नामधेयस्य सुषमा नाम्याः नियामी नामधेयस्य सह कुटुंबानां सुपर्णासगोत्रोर्भवस्य नागराज नामधेयस्य मधुमती नाम्याः मानसा नाम्याः धनुष नामधेयस्य सह कुटुंबानां सृष्टिगोत्राणां रामचंद्रराव नामधेयस्य वेंडुर्ति नाम्याः उमाराणी वेंडुर्ति नामधेयस्य दुर्गा प्रसाद नाम्याः वेंडुर्ति नाम्याः साई सीता नामधेयस्य लक्ष्मीदेवी वेंडुर्ति नाम्याः सह कुटुंबानां वनवालगोत्राणां किरण कुमार नामधेयस्य सुभाषिनी नाम्याः श्रीरामचंद्र नामधेयस्य सह कुटुंबानां शिवगोत्राणां सुब्रह्मण्य नामधेयस्य वैद्यनाथ नामधेयस्य नलिनी नाम्याः वल्लीकन्या नामधेयस्य दैवानी नाम्याः सह कुटुंबानां विश्वामित्रगोत्राणां मंगलदासन नामधेयस्य देविका रानी नाम्याः मंगलप्रीतं नामधेयस्य लोटे नाम्याः लोटे निजिक्षा नामधेयस्य प्रीतं नामधेयस्य मंगल सौंदर्य नाम्याः सह कुटुंबानां सत्रशील मल्लुगोत्राणां गीता मीशा नाम्याः हिप्पानी नामधेयस्य वेंकटा नाम्याः नागशेषमणि नाम्याः सह कुटुंबानां काश्यपगोत्राणां अदिति कमराकर नामधेयस्य कर्माकर नामधेयस्य शैलेश कर्माकर नामधेयस्य कुमारी नूपुर कर्माकर नामधेयस्य सह कुटुंबानां वशिष्ठगोत्राणां दीना माधव अभ्यंकर नामधेयस्य सह कुटुंबानां कौंडिन्यगोत्रोर्णां किरण वर्मा कालिदेन्ति नाम्याः रविकुमार वर्मा कालिदेन्ति नामधेयस्य शांता कुमारी कालिदेन्ति नामधेयस्य सह कुटुंबानां हरिद्रगोत्राणां भारत काशीनाथ पत्रे नामधेयस्य भाविका नाम्याः हर्ष नामधेयस्य दिशा भारत पत्रे नामधेयस्य सह कुटुंबानां मद्गल्यगोत्राणां वागीश नामधेयस्य दीना नाम्याः सुप्रिया नाम्याः सुरभि नामधेयस्य सह कुटुंबानां शिवगोत्राणां चित्रा नामधेयस्य विश्वनाथ नामधेयस्य सुलोचना नाम्याः नित्यानंद नामधेयस्य भुवनेश्वरी नाम्याः विशाल कार्तिक नामधेयस्य सुंदरवेलु नामधेयस्य ललैवाणी नामधेयस्य मनीष नामधेयस्य हरिनाथ नामधेयस्य विष्णुगोत्राणां आनंदराम नामधेयस्य चित्रा नाम्याः अनुष्का नामधेयस्य सह कुटुंबानां शैव वल्ललार गोत्राणां माणिक्यं नामधेयस्य सुबलक्ष्मी नाम्याः परमशिवन नामधेयस्य वेट्रिवेल मेडिकल व्यापारस्थलेषु वेट्रिवेल फार्मा व्यापारस्थलेषु सह कुटुंबानां शिवगोत्राणां राजेश्वरी आनंदराज नामधेयस्य आनंदराज नामधेयस्य बद्री नामधेयस्य भारत नामधेयस्य दश्विता नाम्याः सह कुटुंबानां काश्यपगोत्राणां
नागार्जुन नामधेयस्य पूर्णिमा राणी नाम्याः सह कुटुम्बानां भारद्वाजगोत्रस्य सुरेश कुमार नामधेयस्य अनुराधा नाम्याः कृष्णमूर्ति नामधेयस्य सत्यवती नाम्याः जाह्नवी देवी नाम्याः नव्यश्री नाम्याः सह कुटुम्बानां विष्णुगोत्राणां राजेश गौड नामधेयस्य सह कुटुम्बानां सनातनगोत्राणां नवीन कुमार मट्टिवाड़ा नामधेयस्य प्रियंका नाम्याः ब्रह्मचारी नामधेयस्य अनसूर्या नाम्याः सह कुटुम्बानां पैटपालगोत्राणां नित्यसाई नामधेयस्य चंद्रकांत नामधेयस्य सह कुटुम्बानां राममोहन अन्नामलै नामधेयस्य अन्नामलै नामधेयस्य मल्लिका नाम्याः राममोहन नामधेयस्य अरुणगिरी नामधेयस्य नवीन सेल्वम नामधेयस्य गोविंदस्वामी नामधेयस्य वलर्मती नाम्याः सह कुटुम्बानां सोमन्त्यगोत्राणां मुरलीकृष्ण नामधेयस्य हंसा कुमारी नामधेयस्य सह कुटुम्बानां जम्बुमहर्षिगोत्राणां सेन्बगवल्ली नाम्याः सोमसुन्दरम आरुमुगम नामधेयस्य सुधाकर आरुमुगम नामधेयस्य मोहनसुन्दरम नामधेयस्य साईलक्ष्मी नाम्याः सह कुटुम्बानां विष्णुगोत्राणां सूरज नामधेयस्य सुब्रह्मण्य नामधेयस्य लीलावती नाम्याः अनुशंकर नामधेयस्य सह कुटुम्बानां विष्णुगोत्राणां मंगलम्मा नामधेयस्य हरिश्चंद्र नामधेयस्य लक्ष्मी अम्मा नामधेयस्य लियोना रिचि नामधेयस्य सह कुटुम्बानां हर्षिना गोत्राणां निर्मला वेंकटेश नामधेयस्य वेंकटेश बाबू नामधेयस्य निर्मला नाम्याः भानुनी नाम्याः नवनी नामधेयस्य सह कुटुम्बानां अदनुलगोत्राणां जगदीश्वर रेड्डी नामधेयस्य अपरंजिता नाम्याः मानस्वी रेड्डी नामधेयस्य सह कुटुम्बानां नेहांस गोत्राणां श्रीकुमार बकारी नामधेयस्य सुरेंद्र कौर बकरी नामधेयस्य श्रेयस बकरी नाम्याः सह कुटुम्बानां धनुर्कुलगोत्राणां विवान कचस्तंभम नामधेयस्य श्रीनिवास राघवेंद्र नामधेयस्य निहारिका नाम्याः दिवान नामधेयस्य विराट नामधेयस्य सह कुटुम्बानां विष्णुगोत्राणां सिल्जा नाम्याः हरिदास नामधेयस्य हर्षता नाम्याः श्रेयादास नामधेयस्य ओमलम नामधेयस्य प्रियंका नाम्याः सुल्वकुमार नामधेयस्य त्रिषा क्षत्रिय नामधेयस्य पर्षित क्षत्रिय नामधेयस्य जया नाम्याः उन्नीकृष्ण नामधेयस्य अश्वती कृष्ण नामधेयस्य राहुल नामधेयस्य सह कुटुम्बानां हरिदशगोत्राणां रूपकुल रविकुमार नामधेयस्य रूपकुल वेंकट यशोदा श्रीशा नाम्याः रूपकुल पनी नीता दशे नामधेयस्य सह कुटुम्बानां लक्ष्मी नाम्याः निवेदा नामधेयस्य जयपाल नामधेयस्य व्यास ऋषिगोत्राणां पूर्णिमा देवी नामधेयस्य धनेश नामधेयस्य गौरी नाम्याः अरुण कुमार नामधेयस्य अनुषा नाम्याः गोपो नामधेयस्य जयंती नाम्याः कादिका नामधेयस्य जयमाला नामधेयस्य श्रवण महर्षि गोत्राणां परशुरामन नामधेयस्य गोपाल रत्नम नामधेयस्य शिवपाद गोत्राणां मुत्तुपळनियप्पन नामधेयस्य राजेश्वरी नाम्याः तिरुमुगम नामधेयस्य करुपय्या नाम्याः वल्ली नामधेयस्य सह कुटुम्बानां विश्वामित्र गोत्राणां कार्तिक नामधेयस्य भगवत नामधेयस्य सह कुटुम्बानां पालमसदि गोत्राणां जगन्मोहन तल्लूरी नामधेयस्य प्रशांति नाम्याः नाग उमा भारतचंद नामधेयस्य सह कुटुम्बानां वसिष्ठगोत्राणां असीम बेरी नामधेयस्य सीमा नाम्याः ईशा नामधेयस्य सह कुटुम्बानां काश्यपगोत्राणां सौमेन्द्र कुमार मुगारी नामधेयस्य मिनाटी मनाटी नाम्याः सस्मिता रानी साहू नाम्याः सताक्षी महांटी नाम्याः सौम्या सुचरिता मनांटी नाम्याः
अदीप बरल नामधेयस्य सुरेंद्र कुमार मनाली नामधेयस्य सह कुटुंबानां गौतम गोत्राणां मंतर श्रीपद हरिकर नामधेयस्य विजयलक्ष्मी श्रीपद हरिकर नामधेयस्य अजिता मंतर हरिकर नामधेयस्य आर्या मंतर हरिकर नामधेयस्य सह कुटुंबानां भारद्वाज गोत्राणां श्रीधर महादेव शर्मा नामधेयस्य सुनीता शेषाम्बाल नामधेयस्य अनायना श्री राजलक्ष्मी नाम्याः अक्षय श्रीनिवासन नामधेयस्य कौंडिन्य गोत्राणां गणेश सुब्रह्मण्यन नामधेयस्य सविता मीनाक्षी नाम्याः अदिति सुब्रह्मण्य नामधेयस्य सह कुटुंबानां भृगुमहर्षि गोत्राणां दक्षिणाल रत्नम नामधेयस्य दर्शनाल रत्नम नामधेयस्य दर्शनाल कमला नाम्याः दर्शनाल सुमलता नाम्याः दर्शनाल रामर नामधेयस्य दर्शनाल लक्ष्मीप्रिया नाम्याः सह कुटुंबानां ज्ञानशीलगोत्राणां कृष्ण चैतन्य रेड्डी नामधेयस्य श्रुति नाम्याः स्कंदा नामधेयस्य सुब्बाराव नामधेयस्य नागकुमारी नाम्याः विकास नामधेयस्य नहरी नाम्याः वेदांश नामधेयस्य सह कुटुंबानां आलम्बय गोत्राणां सौमी महानायक नामधेयस्य सुब्रा महानायक नामधेयस्य अचिंत्य महानायक नामधेयस्य सह कुटुंबानां मार्कंडेय गोत्राणां राजेश राजमौली चिल्लेरी नामधेयस्य ममता राजेश चिल्लेरी नामधेयस्य कृतिका राजेश चिल्लेरी नामधेयस्य रुद्रांश राजेश चिल्लेरी नामधेयस्य राजमौली अंबानी चिल्लेरी नामधेयस्य यशोदा राजेश चिल्लेरी नामधेयस्य अंबिका राजमौली चिल्लेरी नामधेयस्य सह कुटुंबानां रीतकर्षि गोत्राणां अपूर्व चक्रवर्ती नामधेयस्य चंदना चक्रवर्ती नामधेयस्य पल्वित चक्रवर्ती नामधेयस्य संबोटी बैनर्जी नामधेयस्य सह कुटुंबानां मार्कंडेय गोत्राणां जक्का सीताराम नामधेयस्य जक्का रघुनाथ रेड्डी नामधेयस्य सुजाता नाम्याः राजराजेश्वरी देव्याः नामधेयस्य साई श्री अविनाश नामधेयस्य कार्तिक कृष्ण नामधेयस्य सह कुटुंबानां सतेलवालु गोत्राणां मौली नामधेयस्य अमूल सेल्वम नामधेयस्य रघुदेवी नाम्याः रेगुवा देवी नाम्याः मौली नामधेयस्य चित्रा नामधेयाः पूजा नाम्याः सुजित नामधेयस्य रेणुका देवी नाम्याः सह कुटुंबानां शिवगोत्राणां हरिश्चिदम्बरम नामधेयस्य लक्ष्मी नाम्याः सह कुटुंबानां आवलगोत्राणां सुदर्शन नामधेयस्य मंजुवाणी नाम्याः नंदारेड्डी नामधेयस्य नीलिमा नाम्याः सह कुटुंबानां काश्यपगोत्राणां राजो ताराचंद नामधेयस्य वाग्वाणी नाम्याः पांडी परमशिवन नामधेयस्य सह कुटुंबानां किरण कुमार नामधेयस्य सह कुटुंबानां जम्बू महर्षि गोत्राणां कुमरन नामधेयस्य ललिता नाम्याः प्रवीण नामधेयस्य दीपक नामधेयस्य सह कुटुंबानां शिवगोत्राणां इलंगोवन नामधेयस्य अनुराधा नाम्याः वनदेवी नामधेयस्य अजय कुमार नामधेयस्य अश्वत्थ नामधेयस्य सह कुटुंबानां क्षेमस्थैर्य धैर्य वीर्य विजय अभयायुरारोग्य अष्टैश्वर्याणामभिवृद्ध्यर्थं धर्मादि चतुर्विध बलपुरुषार्थ सिद्ध्यर्थं कुटुंबानां कुटुंबस्य उचितकाले विवाह प्राप्त्यर्थं पुत्रसन्तति प्राप्त्यर्थं नूतन ग्रह प्रवेश प्राप्त्यर्थं पुत्र्याः पुत्रस्य अपार सरस्वती कटाक्ष विद्याहंस प्राप्त्यर्थं आदित्यादि नवग्रह दोष निवर्त्यर्थं अष्टैश्वर्य महालक्ष्मी देवतानुग्रह सिद्ध्यर्थं कुलदेवता ग्रामदेवता इष्टदेवता वंश पारंपर्य देवता त्रयस्त्रिंशत्कोटि देवतानुग्रह सिद्ध्यर्थं दृष्टिदोष भूमिदोष वास्तुदोष समस्त दृष्टिदोष पीठा परिहार संकट निवारण सिद्ध्यर्थं मनस्संतोष प्राप्त्यर्थं मनस्संकट निवारण सिद्ध्यर्थं अखिलांडकोटि ब्रह्मांड नायकस्य अखिलाधारस्य अखिलवरेण्यस्य अखिलचरेण्यस्य स्वामिनः श्री महालक्ष्मी अंबिका समेत
श्री महाविष्णुस्वामी प्रसादसिद्ध्यर्थम् अरुणाचलक्षेत्रस्य श्री सुदर्शनदेवता पूजाज्ञं यन्त्रपूजाज्ञं सुदर्शनदेवता होमाज्ञं च अद्य करिष्ये।